विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय धारणाय कर जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगादिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तप्रियाय भवरोग भयापहाय उग्राय दुःखभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्भराय शवभस्म विलेपनाय फालीक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्य दुःखदहनाय नमः शिवाय पञ्चाननाय फलिराज विभूषणाय हेमाङ्कुशाय भुवनत्रय मण्डिताय तमोपयाय दारिद्र्य दुःख दहनाय नमः शिवाय दारिद्र्य दुःख दहनाय नमः शिवाय कालान्तकाय कमलासन पूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय लक्षणलक्षिताय दारिद्र्य दुःख दहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रिया तारणाय पुण्याय पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय दहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीताप्रियाय वृषभेश्वर वाहनाय माताङ्ग चर्म वसनाय महेश्वराय दारिद्र्य दुःख दहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोग निवारणम् सर्वसंपत्करं शीघ्रम् पुत्र पौत्रादिवर्धनम् त्रिसन्ध्यम् पटे नित्यं नहि स्वर्गमवाप्नोयाति इति स्त्रीवसिष्ठविरचितं दारिद्र्यदुःखशिवस्तोत्रं सम्पूर्णम्